श्री प्रत्यंगिरा सूक्तम् अथर्ववेदोक्तम् यां कल्पयन्ति वहतौ वधूमिव विश्वरूपां हस्तकृतां चिकित्सवः साराध्ये त्वपनुदां येनां श्रीशन्वती नस्वती कर्णिनीं कृत्याकृता संवृता विश्वरूपा साराध्ये त्वपनुदां येनां शूद्रकृता राजकृता श्रीकृता ब्रह्मभिः कृता जायापत्या नुत्येवं कर्तारं बन्धुवच्छतु अनयाहमोषध्वां सर्वाः कृत्या अदूदुषं यां क्षेत्रे चकुर्यां घोषयां वा ते पुरुषेषु अगमस्त्वदकृते शपथः शपथीयते प्रहिन्मो यतां कृत्या कृतं हनत् प्रतीचीन अंगिरसोद्यक्षो नः पुरोहितः प्रतीचिः कृत्या आकृत्यात् मून्कृत्या कुतो जहि यस्वोत्वा च परेहेति प्रतिकूलमुदायमं तं कृत्येऽभिनिर्वतस्य मास्मानिच्छो अनागसः यस्ते परूंषि संदधौ रतस्वेयर्बुद्धिया तं गच्छ तत्र तेयन नमज्ञातस्तेयं जनः ये त्वां कृत्वा लेभिरे विद्वला अभिचारिणः शीध्वं कृत्यादूषणं प्रतिवर्मं पुनसरं तेन त्वा स्नपयामसि यदुर्भगां प्रसृपितां मृतवत्सामुपेयीम् अपेतु सर्वं मत्पापं द्रविणं मोपं तिष्ठतु यत्ते पितृभ्यो ददतो यज्ञे वा नाम जगृहुः सन्देश्यात् सर्वस्मात् पापादिपा मुच्यन्तु त्वौषधीः देवैन सात्प्रीत्या नामग्रहात् सदेश्याभिनिष्कृतात् मुच्यन्तु त्वां विरुतो वीर्येण ब्रह्मणा ऋग्भिः पयस ऋषीणां यथा वातश्चावयति भूम्यां रेणुमन्तीरि छाच्छुभाम् एवं मत्सर्वं दुर्भूतं ब्रह्मणुत्तमपायति अपक्राम नानदति विनद्दा गर्दभीवं कर्तृन्न च श्वेतो नृतां ब्रह्मणा वीर्यावता अयं पन्था कृत्येति वा नयामोऽभिप्रहितां प्रति त्वां प्रहिन्मः तेनाभियाहि भुजन्नस्वतीव वाहिनी विश्वरूपा कुरूटिनी पराक्ते ज्योतिरपतं ते अर्वागन्यात्र स्म दयना कृणुष्वः परे नेहि नवति नाव्या अतिदुर्गाः श्रोयामां चनिष्ठा परे हि वातयव वृक्षान् मृणीः पादय मां गमस्वं पुरुषमुच्चिष येषां कर्तॄन् निवृत्त्येतः कृत्ये प्रजास्वात्वायं बोधय यां ते ब्रह्मर्षियां श्मशाने क्षेत्रे कृत्यां बलगं वा निचकुः अग्रो वा त्वा गार्हपत्ये विचेरुः पाकं सन्तं धीरतरा अनागसम् उपाह्यतमनुबुद्धं निकातं वैरत्यासन्वन्विदं कर्त्रं तदेतु यत् अभृतं तत्राश्व इव हि वर्ततां हम तु कृत्याकृतः प्रजां स्वयासा असयः सन्ति नो गृहे विद्या तै कृत्ये यतिदा पम्रुषि उत्तिष्ठैव परे हीतो ज्ञाते किमि हेचसि ग्रीवास्यै कृत्ये पादौ चापि कर्त्स्यामि निर्द्रव इन्द्राग्री अस्मान् रक्षतां यौ प्रजानां प्रजावती सोमो राजाधिपा मृडिता च भूतस्य नः पतयो मृडयन्तु भवा शर्वास्यतां पापकृतै कृत्याकृते दुष्कृते विद्युतं देवहेतिं यद्येयतद्विपदी चतुष्पदी कृत्याकृता संवृता विश्वरूपा सेतोष्ठापदी भूत्वा पुनः परेहि दक्षिणे अभ्यक्ताक्ता स्वरं कृता सर्वं भरन्ति दुरितं परेहि जानीहि कृत्ये कर्तारं दुहितेव पितरं स्वं परेहि कृत्ये मा तिष्ठो विद्यस्यैव पदं नय मृगः स मृगयुस्त्वं न त्वा निर्कर्तुमर्हति उत हन्ति पूर्वासिनं प्रत्यादायापरयिष्वा उत पूर्वस्य निघ्नतो निहन्त्यपरः पतिः एतद्विष्णु मे वचोति यत एत यस्वां चकार तं प्रति अनागो हत्या वै भीमा कृत्ये मानो गामश्वं पुरुषं वदि यत्र यत्रासि निहिता ततस्वोतापयामसि पर्णाल्लगीयासि भव यदि तमसावृता जालैनाभिहिता इव सर्वाः संलुप्तेयः कृत्याः पुनः कर्त्रे
हिन्मसि कृत्याकृतो वलग्निनोर्बिनिष्कारिणः प्रजां मृणीः कृत्ये मोचिषोन्मुत्कृत्या कृतौ जहि यथा सूर्यो मुच्यते तमसपरि रात्रिं जहाशुषश्च केतून् एवाहं सर्वदुर्भूतं कर्त्रं कृत्याकृतं कृतं हस्तीव रजो दुरितं जहामि